श्री आदित्य प्रातस्मरणम्। प्रातस्मरामि खलु तत् सवितुर्वरेण्यम् रूपं हिमण्डलमृचोद तनुर्यजूंषि सामानियश्च किरणा प्रभवादि हेतुम् ब्रह्मा हरात्मकमलक्ष्यम् अचिञ्च रूपम्। प्रातन्नमामि तरणिं तनुमाङ्मनोभिः ब्रह्मेन्द्रपूर्वकसुरैर्नुतमर्चितं च वृष्टिप्रमोचन विनिग्रहहेतुभूतम् त्रैलोक्यपालनपरम् त्रिगुणात्मकं च। प्रातर्भजामि सवितारमनन्तशक्तिम् पापौघशत्रुभयरोगहरं परं च तं सर्वलोककलनात्मककालमूर्तिम् संसारबन्धनविमोचनम् आदिदेवम्। श्लोकत्रयमिदं भानोः प्रातःकाले पठेत्तु यः सर्वं व्याधिविनिर्मुक्तः परं सुखमवाप्नुयात् इति आदित्यप्रातस्मरणम्। आदिदेव नमस्तुभ्यं प्रसीद मम भास्कर दिवाकर नमस्तुभ्यं प्रभाकर नमोस्तुते। सप्ताश्वरथमारूढं प्रचण्डं कश्यपात्मजं श्वेतपद्मधरं देवं तं सूर्यं प्रणमाम्यहम्। लोहितं रथमारूढं सर्वलोकपितामहं महापापहरं देवं तं सूर्यं प्रणमाम्यहम्। त्रैगुण्यं च महाशूरं ब्रह्म विष्णु महेश्वरं महापापहरं देवं तं सूर्यं प्रणमाम्यहम्। ब्रह्मितं तेजसां पुञ्जं वायुराकाशमेव च प्रयञ्च सर्वलोकानां तं सूर्यं प्रणमाम्यहम्। बन्धूकपुष्पसङ्काशं हरकुण्डलभूषितं एकचक्रधरं देवं तं सूर्यं प्रणमाम्यहम्। आ
तम सूर्यं लोककर्तारं महातेजः प्रदीपनं महापापहरं देवं तं सूर्यं प्रणमाम्यहम् तं सूर्यं जगतां नाथं ज्ञानप्राकाश्यमोक्षदम् महापापहरं देवं तं सूर्यं प्रणमाम्यहम् सूर्याष्टकं पठेन्नित्यं ग्रहपीडा प्रणाशनम् अपुत्रो लभते पुत्रं दरिद्रो धनवान् भवे आमिषं मधुपानञ्च यः करोति रवेर्दिने सप्तजन्म भवेद्रोगी जन्म जन्म दरिद्रता स्त्री तैल मधुमांसानि ये त्यजन्ति रवेर्दिने नव्याधिशोक दारिद्र्यं सूर्यलोकं च गच्छति इति सूर्याष्टकम्। श्री आदित्य कवचम् अस्य श्री आदित्य कवच स्तोत्र महामंत्रस्य अगस्त्यो भगवान् ऋषिः अनुष्ठुप् छन्दः आदित्यो देवता श्रीं बीजं नीं शक्तिः सूं कीलकं मम आदित्य प्रसाद सिद्ध्यर्थे जपे विनियोगः ध्यानम् जपाकुसुम संकाशं द्विभुजं पद्महस्तकं सिन्दूराम्बरमाल्यं च रक्तगन्धानुलेपनं माणिक्यरत्नखचित सर्वाभरणभूषितं सप्ताश्वरधवाहं तु मेरुं चैव प्रदक्षिणं देवासुरवरैर्वन्द्यं घृणिभिः परिसेवितं ध्यायेत्पटेत् सुवर्णाभं सूर्यस्य कवचं मुदा घृणिः पातु शिरोदेशे सूर्यः पातु ललाटकम् आदित्यो लोचने पातु श्रुती पातु दिवाकरः घ्राणं पातु सदा भानुः मुखं पातु सदा रविः जिह्वां पातु जगन्नेत्रः कण्ठं पातु विभावसुः स्कन्धौ ग्रहपतिः पातु भुजौ पातु प्रभाकरः करावब्जकरः पातु हृदयं पातु नभोमणिः द्वादशात्माकटिं पातु सविता पातु सग्धिनी ऊरू पातु सुरश्रेष्ठो जानुनी पातु भास्करः जङ्घे मे पातु मार्ताण्डो गुल्भौ पातु त्विषाम्पतिः पादौ दिनमणिः पातु पातु मित्रोऽखिलं वपुः आदित्यकवचं पुण्यम् अभेद्यं वज्रसन्निभं सर्वरोगभयादिभ्यो मुच्यतेनात्र संशयः संवत्सरमुपासित्वा साम्राज्यपदवीं लभेत् ध्यानम् अनेकरत्नसंयुक्तं स्वर्णमाणिक्यभूषणं कल्पवृक्षसमाकीर्णं कदम्बकुसुमप्रियम् अशेषरोगशान्त्यर्थ्यं ध्यायेदादित्यमण्डलम् सिन्दूरवर्णाय सुमण्डलाय सुवर्णरत्नाभरणाय तुभ्यं पद्मादिनेत्रे च सुपङ्कजाय ब्रह्मेन्द्रनारायणशङ्कराय
संरक्त चूर्णम ससुवर्णतोयम् सकुंकुमाभम् सकुशम् सपुष्पम् प्रदत्तमादाय च क्षेमपात्रे प्रशस्तनादम् भगवन् प्रसीद इति श्री पद्मपुराणे आदित्यकवचम् सम्पूर्णम्। श्री आदित्यस्तोत्रम् अस्य श्री भगवदादित्यस्तोत्र महामंत्रस्य अगस्त्यो भगवान् ऋषिः अनुष्ठुप् छन्दः सूर्यनारायणो देवता सूम बीजम् यम शक्तिः मम कीलकम् मम आदित्य प्रसाद सिद्ध्यर्थे जपे विनियोगः आदित्याय अंगुष्ठाभ्याम् नमः अर्काय तर्जनीभ्याम् नमः दिवाकराय मध्यमाभ्याम् नमः प्रभाकराय अनामिकाभ्याम् नमः सहस्रकिरणाय कनिष्ठिकाभ्याम् नमः मार्ताण्डाय करतलकरपृष्ठाभ्याम् नमः आदित्याय हृदयाय नमः अर्काय शिरसे स्वाहा दिवाकराय शिखायै वशटु प्रभाकराय कवचाय हुम् सहस्रकिरणाय नेत्रत्रयाय वंशटु मार्ताण्डाय अस्त्राय फटु ओम् भूर्भुवस्सुवरोमिति दिग्बन्धः। ध्यानम् ध्यायेत् सूर्यमनन्तकोटिकिरणम् तेजोमयम् भास्करम् भक्तारामभयप्रदम् दिनकरम् ज्योतिर्मयम् शङ्करम् आदित्यम् जगदीशमच्युतमयम् त्रैलोक्यचूडामणिम् भक्ताभीष्टवरप्रदम् दिनमणिम् मार्ताण्डमाद्यम् शुभम् ओम् कालात्मा सर्वभूतात्मा वेदात्मा विश्वतो मुखः जन्ममृत्युजराव्याधि संसारभयनाशनः ब्रह्मस्वरूप उदये मध्याह्ने तु महेश्वरः अस्तकाले स्वयं विष्णुः त्रयी मूर्तिर्द्रिवाकरः एकचक्ररथो यस्य दिव्यः कनकभूषितः सोऽयं भवतु न प्रीतः पद्महस्तो दिवाकरः पद्महस्तपरं ज्योतिः परेशाय नमो नमः अण्डयोनिर्महासाक्षी आदित्याय नमो नमः कमलासनदेवेश आदित्याय नमो नमः धर्ममूर्तिर्दयामूर्तिः सत्त्वमूर्तिर्नमो नमः सकलेशाय सूर्याय क्षान्तेशाय नमो नमः क्षयापस्मारगुल्मादि दुर्दोषव्याधिनाशनम् सर्वज्वरहरम् चैव कुक्षिरोगनिवारणम् एतत्स्तोत्रम् शिवप्रोक्तम् सर्वसिद्धिकरम् परम् सर्वसम्पत्करम् चैव सर्वाभीष्टप्रदायकम् इति आदित्यस्तोत्रम् सम्पूर्णम्। श्री सूर्यमण्डलाष्टकम् नमस्तवित्रे जगदेकचक्षुषे जगत्प्रसूतिस्थितिनाशहेतवे त्रयीमयाय त्रिगुणात्मधारिणे विरिञ्चि नारायण शङ्करात्मने यन्मण्डलम् दीप्तिकरम् विशालम् रत्नप्रभम् तीव्रमनादिरूपम् दारिद्र्यदुःखक्षयकारणम् च पुनातु माम् तत्सवितुर्वरेण्यम् पुनातु माम् तत्सवितुर्वरेण्यम् यन्मण्डलम् देवगणैः सुपूजितम् विप्रैस्तुतम् भावनमुक्तिकोविदम् तम् देवदेवम् प्रणमामि सूर्यम् पुनातु माम् तत्सवितुर्वरेण्यम् पुनातु माम् तत्सवितुर्वरेण्यम् यन्मण्डलम् ज्ञानघनत्वगम्यम् त्रैलोक्यपूज्यम् त्रिगुणात्मरूपम्
समस्त तेजोमय दिव्य रूपं पुनातु मां तत्सवितुर्वरेण्यं पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं गूढमति प्रबोधं धर्मस्य वृद्धिं कुरुते जनानां यत्सर्वपापक्षयकारणं च पुनातु मां तत्सवितुर्वरेण्यं पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं व्याधिविनाशदक्षं यद्दृग्यजुस्सामसु सम्प्रगीतं प्रकाशितं येन च भूर्भुवस्वः पुनातु मां तत्सवितुर्वरेण्यं पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं वेदविदो वदन्ति गायन्ति यच्चारणसिद्धसङ्घाः यद्योगिनो योगजुषां च सङ्घाः पुनातु मां तत्सवितुर्वरेण्यं पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं सर्वजनेषु पूजितं ज्योतिश्च कुर्यादिहमत्य लोके यत्कालकल्पक्षयकारणं च पुनातु मां तत्सवितुर्वरेण्यं पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं विश्वश्रुयां प्रसिद्धं उत्पत्तिरक्षाप्रलयप्रगल्भं यस्मिन् जगत्संहरतेऽखिलं च पुनातु मां तत्सवितुर्वरेण्यं पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं सर्वगतश्च विष्णोः आत्मा परं धाम विशुद्धतत्त्वं सूक्ष्मान्तरैर्योगपथानुगम्यं पुनातु मां तत्सवितुर्वरेण्यं पुनातु मां तत्सवितुर्वरेण्यम् इति श्रीसूर्यमण्डलाष्टकं सम्पूर्णम्। प्रातस्मरामि खलु तत्सवितुर्वरेण्यम् रूपं हिमण्डलमृचोदतनुर्यजूंषि सामानियश्च किरणाप्रभवादिहेतुं ब्रह्माहरात्मकमलक्ष्यम् अचिन्त्यरूपम्।